श्रीगुरुभ्यो नमः। अभिलातकम् एकं ब्रह्मैव द्वितीयं नमस्तम् एकं ब्रह्मैव अद्वितीयं समस्तं सत्यं सत्यं सेहनानास्ति किञ्चित् एकं ब्रह्मैव अद्वितीयं समस्तं सत्यं सत्यं सेह नानास्ति किञ्चित् एको रुद्रो न द्वितीयो न एको रुद्रो न द्वितीयो वदन्ते तस्मादेकं त्वां प्रपद्ये महेशम् एकं ब्रह्मैव अद्वितीयं समस्तं सत्यं सत्यं नेह नानास्ति किञ्चित् एको रुद्रो न द्वितीयो वा तत्थे तस्मादेकं त्वां प्रपद्ये महेशम् कर्ता हर्ता त्वं हि सर्वस्य शम्भो नानारूपेषु एकरूपोऽपि अरूपः यद्वत् प्रत्यग्धर्म एको अपि अनेकः तस्मात् नान्यं त्वां विशेषं प्रपद्ये रज्जौ सर्पं सुप्तिकायां च रव्यं नीरैः पूरैः तन्मृगाख्ये मरीचौ यद्वत् तद्वत् विश्वक्येषः प्रपञ्चः यस्मिन् ज्ञाते तं प्रपद्ये महेशं तो ये शैत्यं दाहकत्वं च वह्नौ तापो भानौ शीतभानौ प्रसादः पुष्पे गन्धः दुग्ध मध्ये अपि नर्भिः पुष्पे गन्धः दुग्धः मध्ये अपि सर्पिः यच्चत् शम्भो त्वं ततः त्वां प्रपद्ये शब्दं गृह्णाति अस्रवाः त्वं हि जिग्रेहे अग्राणं त्वं व्यङ्ग्रिः अयासि दूरात् व्यक्तः पश्येन् त्वं रसज्ञो अजिह्वः कः त्वां सम्यक् वेत्ति अतः त्वां प्रपद्ये नोपेदत्वां ईशा साक्षात् विवेद नो वा विष्णुः नो विधाता अखिलस्य नो योगीन्द्राः सेन्द्रमुख्या च देवा भक्तो वेदत्वाम् अतस्त्वां प्रपद्ये नो तो गोत्रं नेष जन्मा विनाख्या नो वा रूपं नैव शीलं न तेजः इत्थं भूतोऽपि ईश्वरः त्वं त्रिलोक्याः सर्वान् कामान् पूरयेः तद्भजे त्वां तत्त्वः सर्वं त्वं हि सर्वं स्मरारे त्वं गौरीशः त्वं च नग्नः अतिशान्तः त्वं वै वृद्धः त्वं युवा त्वं च बालः त्वं यत्किं नापि अतः त्वां नतोऽहम् त्वत्तः सर्वं त्वं हि सर्वं स्मरारे त्वं गिरीशं त्वं गौरीशं त्वं च नग्नः अतिशान्तः त्वं वै वृद्धः त्वं युवा त्वं च बालः तत्त्वं यत्किं नापि अतः त्वां नतोऽहम् श्रीगुरुभ्यो नमः हरिः ओम् ॐ तत्सत्।